ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु प्रागिवीयप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुर्थः पाठः गतपाठः प्रवृत्तः। अस्मिन् चतुर्थे पाठे वयं तावत् यद्यत् पठितवन्तः तद् एकवारं पठामः। सर्वादौ तत्र मानपश्वङ्गयोः कन्दुकौ च इति सूत्रम् अस्माभिः पठितं। तत्र षष्ठाष्टमशब्दाभ्यां नाम षष्ठशब्दः अष्टम इति च शब्दः आभ्यां शब्दाभ्यां क्रमेण कण्लुकौ स्तः माने पश्वङ्गे च वाच्ये इति तत्र सूत्रस्य अस्माभिः अर्थः तस्य दृष्टः। समीचीनं। तत्र उदाहरणं दृष्टं षष्ठको भागः मानञ्चेत् इति। षष्ठकः इति उदाहरणं तत्र साधितं। ततः अष्टमो भागः पश्वङ्गं चेत् नाम पश्वङ्गं चेत् तर्हि अष्टमो भागः इत्येवं रीत्या उदाहरणं तत्र ज्ञेयं। न्यस्यानो वा लुक् पक्षे इति तत्र उक्तं। चकाराद् यथा प्राप्तम् अर्थात् षष्ठः षाष्ठः अष्टमः आष्टमः इति अन्यानि रूपाणि तत्र विकल्पसहितानि सिद्धानि भवन्ति। तत्र सिद्धान्तः कश्चन श्रुतः यत् महाविभाषया सिद्धे लुग्वचनं पूर्वत्र ज्ञानौ नित्यौ इति ज्ञापयति इति। नाम गतसूत्रे नित्यतया विधीयेते इति। प्रकृते तु अर्थविशेषे सति तयोः विकल्पः भवत्येव लुगारम्भसामर्थ्यात्। तदनन्तरम् एकादाकिनिच्चासहाये इति सूत्रम् अग्रे अस्माभिः पठितम्। तस्य अर्थः दृष्टः यत् असहायवाचकात् एकशब्दात् स्वार्थे आकिनिच् इति प्रत्ययः भवति इति। समीचीनं। तत्र एकाकी एककः एकः इति एवं रीत्या त्रीणि रूपाणि तानि इमानि अस्माभिः साधितानि। तदनन्तरं भूतपूर्वे चरट् इति रूपम् इति सूत्रं पठितं। भूतपूर्वे वर्तमानात् प्रातिपदिकात् स्वार्थे चरट् प्रत्ययः स्यात् इति तस्य अर्थः दृष्टः। आढ्यो भूतपूर्वः आढ्यचरः इति उदाहरणं साधितं। षष्ठ्यारूप्य च इति अग्रे सूत्रं पठितं। तत्र भूतपूर्वे सम्बन्धे या षष्ठी तदन्तात् स्वार्थे रूप्यः स्यात् इति अर्थः तस्य अस्माभिः दृष्टः। तत्र षष्ठ्यन्तात् भूतपूर्वे अर्थे रूप्यः स्यात् चरट् च इति मूले च अर्थः दृष्टः। ततः कृष्णस्य भूतपूर्वः गौः कृष्णरूप्यः कृष्णचरः इति सूत्रद्वयं पठितं। ततश्च तसिरादिषु रूप्यस्य अपरिगणितत्वान्न पुंवत् इति कश्चन सिद्धान्तः नाम पूर्वं पठितः विषयः अत्र स्मारितः। अतः शुभ्रायाः भूतपूर्वः शुभ्रारूप्यः इत्येव उदाहरणं भवति। तत्र पुंवदभावः न भवति, शुभ्ररूप्यः इति तु न भवति इति च तत्र अस्माभिः दृष्टं। समीचीनं। ततः तत्र अतिशायने तमविष्ठनौ इति सूत्रम् अग्रे अस्माभिः पठितं। तस्य अतिशयविशिष्टार्थवृत्तेः स्वार्थे एतौ स्तः नाम एतौ प्रत्ययौ भवतः इति नाम तमप् अपि च इष्ठन् इति अर्थः दृष्टः सूत्रस्य। तत्र उदाहृतम् अयम् येषाम् अतिशयेन आढ्यः आढ्यतमः।
लघुतमः लघिष्ठः इति रूपद्वयम् इतोपि तत्र साधितं। तदनन्तरं तत्र अस्माभिः सूत्रं पठितं तिङश्च। तिङन्तात् अतिशये द्योत्ये तमप् स्यात् इति तस्य अर्थः दृष्टः। अर्थः दृष्टः, उदाहरणं तु द्रष्टव्यं वर्तते। तस्य उदाहरणस्य उपस्थापनात् पूर्वं तत्र सूत्रम् एकम् इतोपि पठितं, नाम तरप्तमपोः घः इति संज्ञा भवति, तद् संज्ञाविधायकं सूत्रं पठितं तरप्तमपौघः इति। इदं सूत्रं पठ्यमानं वर्तते अस्माभिः वस्तुतः, यतः व्याख्यायाम् एतत् सूत्रसम्बद्धाः केचन विचाराः ये उक्ताः वर्तन्ते, ते विचाराः अस्माभिः इतोपि अत्र श्रोतव्याः वर्तन्ते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। तमप् स्यादिति अजादिगुणवचनादेव इति नियमात् इष्ठन्नानुवर्तते इति भावः। तदनन्तरं तरप्तमपौघः प्रथमस्य प्रथमपादे सूत्रमिदम् एतावदेव अस्माभिः गते पाठे तत्र पठितं। तरप्तमपौघः इति यद्यपि सूत्रस्य अर्थः सरलः, तत्र क्लेशो नास्ति। तत्र मूले वक्ष्यते, सूत्रार्थः वक्ष्यते, व्याख्यागताः विचाराः अपि अस्माभिः पठिष्यन्ते। एवञ्च अयं तत्र तद्धितेषु प्रागिवीयप्रकरणस्यास्य चतुर्थः पाठः गतपाठः अस्माकं क्रमे सम्पन्नः। अधुना तावत् प्रागिवीयप्रकरणस्यास्य पञ्चमः पाठः अस्माकं क्रमे तत्र भवति आरब्धः। समीचीनं। तत्र उच्यते, आदौ मूले सूत्रार्थं पश्यामः। एतौ घसंज्ञौ स्तः, नाम तरप् अपि च तमप् इत्येतौ द्वौ यौ स्तः, अनयोः घ इति संज्ञा भवति। घसंज्ञायाः प्रयोजनानि सन्ति। घरूपकल्पप्चे लड्ब्रुव इत्यादि इति सूत्रं यत् पूर्वं पठितम् अस्ति अस्माभिः, तत्रापि घसंज्ञायाः प्रयोजनं दृष्टं। परन्तु घसंज्ञाविधायकं सूत्रं तु अधुना पठ्यमानं वर्तते। सम्यक् व्याख्याता कथयति, आतिशायनिकप्रकरणान्ते पितौघः तादीघः इति वा वक्तव्ये, प्रकरणान्तरे पृथक् गुरुसूत्रकरणम् अत्यन्तस्वार्थिकमपि तर्पं ज्ञापयति। नाम वस्तुतः आतिशायनिकप्रकरणं यद् वर्तते, नाम अस्मिन् अर्थे यत्र प्रत्ययाः अधुना उच्यमानाः वर्तन्ते, तस्य अन्ते खलु आगत्य वक्तव्यम्, अथवा तस्मिन् प्रकरणे वा क्वचिदागत्य वक्तव्यं खलु यत् एतौ प्रत्ययौ तत्र घसंज्ञकौ भवतः, वा न वा? तमप्रत्ययस्य विधानं तद्धितेषु, तरप् इति प्रत्ययस्यापि विधानं तद्धितेषु। आतिशायनार्थे अत्र प्रकृते पठ्यमानं वर्तते एतत् प्रत्ययद्वयं। तर्हि तस्य घसंज्ञायाः कथनं तत्र प्रथमे पादे कर्तव्यम् इति कुतः? सर्वाः अपि अष्टाध्याय्याः संज्ञाः प्रथमे पादे एव उक्ताः इति तु नास्ति खलु। ततः बहिः अपि बह्व्यः संज्ञाः दृश्यन्ते। अतः घसंज्ञा वक्तव्या एव चेत् अत्रैव खलु वक्तव्यं। तदेव कथयन् अस्ति। किं पश्यन्तु, आतिशायनिकप्रत्ययप्रकरणान्ते, नाम अतिशायनार्थे ये प्रत्ययाः अत्र विधीयमानाः वर्तन्ते, तत्प्रत्ययसम्बन्धी यत् प्रकरणं वर्तते तस्य अन्ते नाम एवं वक्तव्यं, पितौघः तादीघः, नाम पितौ यौ स्तः प्रत्ययौ तरप् वा तमप् वा तौ घसंज्ञां भवतः, किञ्च तादीघः तयोः तकारादित्वमपि भवेत्, एवं खलु।
तर्हि एवं रीत्या लघुसूत्रद्वयं प्रकरणान्ते एव कर्तुं शक्यते खलु कथयति इति वा वक्तव्ये, नाम एवं वक्तव्ये, नाम अथवा एवं वक्तुं शक्नोति स्म खलु सूत्रकारः। कथयति प्रकरणान्तरे, पूर्वं प्रकरणान्ते इत्युक्तं, प्रकरणान्ते नाम आतिशायनिकप्रकरणं यद् वर्तते तस्य अन्ते, इदानीम् उच्यते अग्रे प्रकरणान्तरे, नाम प्रकरणान्तरं किं, तत्र प्रथमाध्यायस्य प्रथमः यः पादः वर्तते तत्र कथयति पृथक् गुरुसूत्रकरणं, नाम पृथक्तया तरप्तमपौघः एतावत् गुरुसूत्रं यत् कृतं तत् किञ्चन सोद्देश्यं कृतं वर्तते, तत्र किमपि सूत्रकारस्य प्रयोजनमस्ति। किं कथयति अत्यन्तस्वार्थिकमपि तर्कं ज्ञापयति, नाम तर्क् प्रत्ययः अत्यन्तस्वार्थिकोऽपि भवति, स्वार्थिकस्तु अस्ति एव परन्तु अत्यन्तस्वार्थिकोऽपि वर्तते, एवं खलु। द्विवचनविभज्योपपदे तरबीयसूनौ, तत्र द्वयोः कस्यचित् विभागे कृते सति द्वयोः कस्यचित् एकस्य निर्धारणे सति तरपं कुर्मः, तस्मिन् अर्थे तु तरप् भवत्येव, परन्तु अत्यन्तस्वार्थिकं नाम केवलः प्रातिपदिकं यद् वर्तते केवलस्य तस्य प्रातिपदिकस्य एव स्वकीयः अर्थः, तत्र अतिशायनादिकम् अथवा द्वाभ्यां कस्यचित् एकस्य निर्धारणं वा इति अर्थः न भवति, केवलस्य प्रातिपदिकस्य अर्थे अपि तरप् भवति इति एतं विषयं ज्ञापयति। अत्र तरप्तमपौघः इति पठित्वा तत्र प्रथमे पादे तरप्तमपौघः इत्यस्य पठनं यत् कृतं वर्तते तत् कथयति, नाम तादृशानि अत्यन्तस्वार्थिकसम्बन्धीनि यानि उदाहरणानि सन्ति तानि तु अग्रे वक्ष्यन्ते, अत्रैव व्याख्यायामेव वक्ष्यन्ते, किञ्च मूले अयं विषयः नोक्तः वर्तते, तथापि वयं विवरणम् अवधानेन श्रुत्वा अवगन्तुं समर्थाः नूनं स्मः एव। समीचीनं। कथयति तस्य आतिशायनिकप्रकरणबहिर्भूतस्य, नाम तस्य कस्य तरप्तमपौघः इति सूत्रस्य, कथयति तस्य आतिशायनिकप्रकरणबहिर्भूतस्य सत्त्वे नाम विद्यमानत्वे तत्सङ्ग्रहार्थं प्रकरणान्तरे, तत्सङ्ग्रहार्थं नाम अतिस्वार्थिकमपि अतिस्वार्थिकोऽपि तरप् स्यात् इति एतद् विषयसङ्ग्रहार्थं प्रकरणान्तरे, तदेव अष्टाध्याय्याः प्रथमपादः यः वर्तते तत्र कथयति सूत्रकरणस्य आवश्यकत्वात् इत्याहुः, नाम तत्र सूत्रकरणं कर्तव्यं, तत्र सूत्रकरणसामर्थ्यात् अत्र अत्र सूत्रस्य अकरणत्वात् अयं सिद्धान्तः ज्ञापितः भवति इति केचन कथयन्ति इति विद्वांसः प्रतिपादयन्ति। कुतः एवं सर्वम् उच्यते, तत्र अभिप्रायः कः, नाम अत्यन्तस्वार्थिकप्रयोगाः क्व सन्ति तदेव कथयति। तेन अल्पाचतरं लोपश्च बलवत्तरः इत्यादि सिद्धम् इति। तत्र अल्पाचतरम् इत्यत्र अल्पाच् शब्दात् तर्प् शब्दः अत्यन्तस्वार्थिकार्थे वर्तते, एवं खलु। लोपश्च बलवत्तरः भाष्ये भवति वार्तिकमिदं, तत्र बलवत्तरः, अत्र बलशब्दात् तरप्रत्ययः अत्यन्तस्वार्थिकः वर्तते। प्रकृते ये अर्थाः उक्ताः सन्ति, नाम द्विवचनविभज्योपपदे तरबीजसूनौ इत्यादयः, ते सर्वेपि अर्थाः तत्र वर्तन्ते इति नास्ति, अथवा सर्वात्मना नापि स्युः, एवं खलु। अतः एतदर्थं तरप्तमपौघः इति तत्र पठितम् इति कथयति व्याख्याता। अयं सिद्धान्तः भाष्ये यदि उक्तः स्यात् तर्हि भाष्यस्य सन्दर्भं तु एषः ददाति स्म एव, परन्तु
इत्याहुः इति कथितवान् अस्ति। तर्हि निश्चयेन नव्येषु वा अथवा प्राचीनेषु वा उद्ग्रन्थेषु अयं विचारः उक्तः स्यात्। कदाचित् भाष्यकारेणापि ध्वनितः स्यात्, वक्तुं न शक्यते, तद् अग्रे एव ज्ञास्यते। नाम अग्रिमाणाम् उद्ग्रन्थानां स्वाध्यायेन एव ज्ञास्यते। समीचीनम्। अस्तु, यद्यपि अयम् अतिरिक्तः विचारः श्रोतव्यः, यावदवगतं तावदवगन्तव्यम्, अन्यथा मूले अथवा सूत्रस्य यः अर्थः एतौ घसौञ्ञौ स्तः तावदेव, एतयोः घसौञ्ञा भवति, तरप् तमप् अर्थात् घसंज्ञा एतयोः भवति। तस्य प्रयोजनमस्ति। प्रयोजनं घरूपकल्प इत्यादि सूत्रपठनवेलायामपि दृष्टम्, अधुनापि अग्रिमसूत्रे अपि अवलोक्यमानं वर्तते अस्माभिः। सम्यक्। तदेवं प्रथमाध्यायस्य प्रथमपादस्य 22तमं सूत्रम् उपस्थाप्य ततः परम् अधुना पञ्चमाध्यायस्य चतुर्थपादस्य सूत्रम् अत्र कथयन् अस्ति ग्रन्थकारः। सूत्रं वर्तते एवम्। अपि च वयं वस्तुतः सूत्रम् इतः पूर्वं तमप्रत्ययविधायकं किं सूत्रम् आरब्धवन्तः स्मः, तिङश्च। मुख्यतया लक्ष्यं किमस्ति, पचति तमां, परन्तु तद्व्याजेन अन्यानि अपि उदाहरणानि अत्र साधयिष्यन्ते। अस्तु, अग्रे सूत्रं भवति किमेत्यव्ययघादां वद्द्रव्यप्रकर्षे। पुनः पठामि, किमेत्यव्ययघादां वद्द्रव्यप्रकर्षे इति। समीचीनं। सूत्रस्य विग्रहः द्रष्टव्यः। व्याख्याता कथयति, आमु इति छेदः, उकारः उच्चारणार्थः। वयं सर्वेषां पदानामपि एकवारं परिचयं कुर्मः। समीचीनं। तत्र प्रथमं पदं भवति सूत्रे किमेत्यव्ययघात् इति पञ्चम्यन्तं पदं भवति। पञ्चमी विभक्तेः एकवचनान्तं भवति। ततः आमु इति द्वितीयं पदं भवति, लुप्तप्रथमाकं पदं भवति। व्याख्यात्रा अतः एव उक्तं खलु आमु इति छेदः, नाम आमु इत्यतः पूर्वम् एकमेव पदं भवति इति भावः। तर्हि द्वितीयं पदं किम्, आमु। तृतीयं पदं किम्, अद्रव्यप्रकर्षे इति तृतीयं पदं भवति। आहत्य त्रीणि पदानि अस्मिन् सूत्रे भवन्ति। समीचीनं। ततः कथयति, किम् एतत् तिङ् अव्यय एतेषां चतुर्णां द्वन्द्वः, अर्थात् किं च एत च तिङ् च अव्ययं च किमेत्यव्ययानि। समीचीनं। तर्हि द्वन्द्वः अस्ति, परन्तु अत्र प्रथमं पदं किम् अस्ति, किमेत्यव्ययघात् इति खलु अस्ति। तस्य अस्माभिः अत्र विग्रहः कर्तव्यः वर्तते। तर्हि किं च एत च तिङ् च अव्ययं च किमेत्यव्ययानि। तत्र किमेत्यव्ययेभ्यः विहितः यः घः, सः किमेत्यव्ययघः भवति। एवं खलु। अथवा किमेत्यव्ययानि प्रकृतयः वर्तन्ते यस्य घस्य, सः घः किमेत्यव्ययघः भवति। व्याख्याता तत्र कथयति, पश्यन्तु, किमेत्यव्ययप्रकृतिको घः इति मध्यमपदलोपि समासः। नाम किमेत्यव्ययानि प्रकृतयः वर्तन्ते यस्य, सः किमेत्यव्ययप्रकृतिकः। किमेत्यव्ययप्रकृतिकश्चायं घश्च इत्यत्र मध्यमपदलोपि समासः क्रियते।
शाकपार्थिवादीनाम् उत्तरपदलोपस्योपसङ्ख्यानम् इत्यनेन मध्यमपदलोपि समासः कर्तुं शक्यते किल। प्रकृतिक इत्यस्य लोपः भवति। तर्हि किमे तिङं व्ययघः इति सिद्ध्यति। तस्मात् किमे तिङं व्ययघात् नाम तादृशः घप्रत्ययः यस्य प्रकृतिः किं भवेत् अथवा एत भवेत् अथवा तिङ् भवेत् अथवा किमपि अव्ययं भवेत्। तादृशः घः किमे तिङं व्ययघः भवति। तस्मात् किमे तिङं व्ययघात् इति पञ्चम्यन्तम्। एवं रीत्या अत्र विग्रहः ज्ञातव्यः। अद्रव्यप्रकर्षे अत्रापि समासः वर्तते। द्रव्यस्य प्रकर्षः द्रव्यप्रकर्षः समीचीनं। न द्रव्यप्रकर्षः अद्रव्यप्रकर्षः तस्मिन् अद्रव्यप्रकर्षे एवं रीत्या तत्र उदाहरणम् अस्माभिः ज्ञेयम्। समीचीनम्। ततः तत्र सूत्रार्थः कर्तव्यः वर्तते। प्रत्ययः परश्च एतद्द्वयमत्र अनुवर्तते। सूत्रार्थः कर्तव्यः। व्याख्याता किं कथयति इति पश्यामः। फलितमाः किम एदन्तात् इत्यादिना एभ्यः इत्यर्थः। मूले पश्यन्तु। किमः किमः एदन्तात् तिङः अव्ययात् च। किम् एतस्मात् एतेन तत् एत इति तत्र तपरकरणं वर्तते। अतः एदन्तः तत्र ग्राह्यः कोऽपि शब्दः। एदन्तात् तदन्तविधिना सह अर्थः लभ्यते। तिङः नाम तिङ् इत्यस्मात् तिप्तसि इत्यादीन् तिङः वयं जानीमः एव। अव्ययाच्च नाम अव्ययं यत्किमपि वर्तते तस्मात् च। विहितः यः घः नाम घप्रत्ययः यः विहितः वर्तते तदन्तात् नाम तादृशघप्रत्ययान्तात् आमुः स्यात्। नाम आमु इति प्रत्ययो भवति न तु द्रव्यप्रकर्षे। आमु इति प्रत्ययः भवति परन्तु द्रव्यप्रकर्षे न भवति। नाम द्रव्यस्य अतिशायार्थे न भवति इति भावः। एवं खलु इति तत्र उच्यते। व्याख्याता उच्यते एभ्यः इति। एभ्यः इत्यर्थः। तर्हि सूत्रार्थः ज्ञातः। वस्तुतः तिङश्च इति अस्माभिः सूत्रमारब्धं वर्तते। तस्य उदाहरणम् अस्य सूत्रस्य नाम किमे तिङं व्ययघानां द्रव्यप्रकर्षे इत्यस्य सूत्रस्य उदाहरणेषु मध्ये एव आगमिष्यति पचति तमाम् इति। ततः पूर्वम् अस्य सूत्रस्य क्रमशः उदाहरणानि ग्रन्थकारेण उच्यमानानि वर्तन्ते। व्याख्याता च तत्र कथयन्नस्ति अग्रे। एवं खलु कथयति किं तमामिति कथयति। तर्हि प्रकृते इदम् येषाम् अतिशयेन किम् कथयति। अत्यन्तस्वार्थिकोऽयं तमप् न तु अतिशायने। तथा चेत् इदं येषाम् अतिशयेन किम् इति विग्रहः न सम्भवति। सः विग्रहः यः मया कृतः सः विग्रहः न युज्यते इति अस्य व्याख्यातुः मतम्। समीचीनं। टीकान्तरेपि एतादृशः विग्रहः कृतः दृश्यते परन्तु सः विग्रहः न युज्यते इति एषः व्याख्याता कथयन्नस्ति। अत्र अन्य उद्ग्रन्थप्रामाण्यम् अथवा भाष्यादिप्रामाण्यं तु द्रष्टव्यं परन्तु तत्र युक्तिमपि दर्शयति। कथयति अत्यन्तस्वार्थिकोऽयं तमप् नाम किम् एतस्य यः स्वकीयः अर्थः वर्तते तस्मिन्नेव अर्थे भवति। अतिशायादयः अन्ये अर्थाः अत्र न वर्तन्ते इति भावः। एतेन अत्यन्तस्वार्थत्वं नाम किम् इत्यपि विषयः स्पष्टः भवति। सम्यक्।
कथयति नाम तत्र कुतः अत्र अतिशायनार्थे प्रत्ययः नास्ति, अत्यन्तस्वार्थिकः एव अयं तमः वर्तते इति तत्र प्रतिपादयति अग्रे व्याख्याता। कथयति किम्, येषाम् अतिशयेन आढ्यः इतिवत् येषाम् अतिशयेन कः इति विग्रहस्य असम्भवात्। नाम येषाम् अतिशयेन कः इति विग्रहः न सम्भवति। समीचीनं। कथयति अग्रे, जातिगुणक्रियासंज्ञाभिः। आं तर्हि रूपमादौ साधयामः, अग्रे पठिष्यामः। किम् एतस्मात् तमप् इति प्रत्ययः भवति खलु। किं तमपि सति किं तम इति तमबन्तः यः किन्तम इति शब्दः वर्तते, तस्मात् किमेतम् इति किमेति व्ययघादाम्बद्रव्यप्रकर्ष इत्यनेन सूत्रेण आमो प्रत्ययः। किन्तम आम इति। किन्तम आम इत्यवस्थायां यस्य च इत्यनेन किन्तम इत्यत्र मकारोत्तरवर्तिनः अकारस्य लोपः क्रियते। किन्तम आम किन्तमाम् इति रूपं सिद्धं भवति। मान्तम् इदं वर्तते, तद्धितान्तं मकारान्तं वर्तते इति कृत्वा नैव तदेव तद्धितश्च सर्वविभक्तिः इत्यनेन अस्य अव्ययत्वं भवति। सम्यक्। किन्तमा इत्येव चिन्तयामि। अस्तु, व्याख्याता अग्रे कथयति, जातिगुणक्रियासंज्ञाभिः समुदायात् एकदेशस्य पृथक्करणं हि निर्धारणम् इति। नाम निर्धारणं किं नाम क्व निर्धारणं प्रवर्तते, यत्र जातिगुणक्रियासंज्ञाभिः समुदायात् एकदेशस्य पृथक्करणं क्रियते, तादृशपृथक्करणं हि निर्धारणम् इत्युच्यते। किं शब्दश्च न जात्याद्यन्यतमप्रवृत्तिनिमित्तकः। किं शब्दः अत्र जातिशब्दवाचकः, गुणशब्दवाचकः, क्रियावाचकः, संज्ञावाचको वा नास्ति इति। जात्यादयः ये वर्तन्ते तेषां प्रवृत्तेः निमित्तभूतः नास्ति अयं किं शब्दः। कथयति, एवञ्च अत्र अतिशयस्य अप्रतीतेः, नाम अतिशायिता अत्र न प्रवर्तते, तस्याः प्रतीतिरेव न भवति। प्रतीतेः द्रव्यप्रकर्षो दूरापास्तिति भावः। नाम द्रव्यप्रकर्षः अत्र न सम्भवति इति भावः। दूरापास्तः नाम दूरात् अपास्यते इति वा, अथवा दूरात् अपास्तः, दूरापास्तः नाम दूरादेव तद् निवार्यते अथवा तस्य निवृत्तिः क्रियते इति चिन्तयामि, यदि अत्र दीर्घः एव ऊकारः अस्ति अस्मिन् पदे दूरापास्त इत्यत्र। समीचीनम्। अग्रे कथयति, प्राण्हेतमाम् इति। नाम किम् एतस्मात्, एतस्य उदाहरणं तु दत्तम्, इदानीं प्राण्हेतमाम् इति कथयति, इत्यस्य उदाहरणं प्रस्तौति। कथयति, प्राण्णः पूर्वाण्णः इति। नाम प्राण्णः इत्यस्य शब्दस्य पूर्वाण्णः इति अर्थः भवति। कथयति, प्राह्णापराह्णम् अध्याह्नाः त्रिसन्ध्यम् इत्यमरः। नाम पूर्वाह्णः अर्थः भवति इत्यत्र अमरस्य प्रामाण्यं ददाति अमरकोशस्य। अग्रे कथयति, अतिशयिते पूर्वाह्णे इत्यर्थः। अत्र अतिशयार्थः युज्यते। तर्हि अतिशयिते पूर्वाह्णे इति विग्रहः अत्र कर्तव्यः। एदन्तः अयं शब्दः वर्तते, प्राण्हे इति अव्ययं भवति, एदन्तम् अव्ययम्। समीचीनं। ततः कथयति, पूर्वावयवगतप्रकर्षात् अह्नः प्रकर्षः बोध्यः। एवं खलु, नाम अत्र प्रकर्षत्वं गम्यते। कथं गम्यते तदत्र उच्यमानं वर्तते। नाम
पूर्वावयवगतप्रकर्षात् अह्नः नाम अह्नः पूर्वावयवः यः वर्तते तस्य तत्र प्रकर्षः अत्र अवगन्तव्यः। अत्र अहर्मद्रव्यं नाम अहः यः वर्तते, अहः नाम दिनं, तद्द्रव्यं नास्ति। कथयति सूर्योदयादारभ्य सूर्यास्तमयावधिकस्य एव कालस्य अहं शब्दार्थत्वात् इति कथयति। तस्य च उदयादिक्रियाघटितत्वात् न द्रव्यत्वम् इति भावः, तस्य द्रव्यत्वं न भवति। एवं खलु। तर्हि अस्तु, प्राह्णे नाम प्राह्णे तमाम् अतिशयिते पूर्वाह्णे इति विग्रहः भवति। सप्तम्यन्तात् अत्र तमप्रत्ययः, प्राह्णे तमप्, समीचीनं। किञ्च प्रकृते तत्र वस्तुतः प्राह्णे तमाम् इति रूपं साधनीयं वर्तते। तत्र प्राह्णे इति यद् वर्तते तत्र सप्तमी या वर्तते तस्याः लुक् न भवति। एवं खलु। सुकोधातुप्रातिपदिकयोः इत्यनेन लुक् न भवति। प्रायः सायं चिरं प्राह्णे प्रगेव्य वेभ्यष्टिडलु तुट्च इत्यत्र एकारान्तत्वनिपातनात्। एवं खलु। अतः प्राह्णे इति तथैव तिष्ठति। प्राह्णे तम, तदनन्तरम् आमो प्रत्ययः भवति। भत्वात् अलोपः, प्राह्णे तम आम्, प्राह्णे तमाम् इति रूपं सिद्धं भवति। समीचीनम्। अग्रे कथयति पचति तमाम्। इदानीं तिङश्च इत्यस्य उदाहरणम् अत्र प्रस्तूयते। अस्माभिः उक्तं खलु तिङन्तात् अतिशये द्योत्ते तमप् स्यात् इति। किन्तमां प्राह्णे तमाम् इत्यादिषु तु इत्यनयोः तु अतिशायने तमविष्ठनौ इत्यनेन एव तमप्रत्ययः तत्र अवगन्तव्यः। एवं खलु। परन्तु किन्तमाम् इत्यत्र वस्तुतः व्याख्यात्र यद्यत् प्रतिपादितं बहु किमपि किं सत्यं, सम्यगेव उक्तं तेन। नाम तत्र जिज्ञासा जायते। नाम अत्र तमप् केन वक्तव्यः? तर्हि अतिशायार्थः एव नास्ति, अत्यन्तस्वार्थः वर्तते। तर्हि तु तमप् अतिशायने तमविष्ठनौ इत्यनेन विधातुं न शक्यः खलु। तर्हि तदेव ज्ञापकं पुरस्कृत्य अत्र अत्यन्तस्वार्थे अपि तमपः प्रवृत्तिः अस्माभिः दर्शनीया स्यात्। किं ज्ञापकं? यदस्माभिः तरप्तमपौघः इत्यत्र पठितं। नाम आतिशायिनिके प्रकरणे अपठित्वा तत्र प्रथमे पादे एतत् सूत्रं यत् पठितं तेन अयं विषयः ज्ञापितः भवति यत् क्वचित् एषः तरप् अत्यन्तस्वार्थे अपि भवति इति तज्ज्ञापकबलात् तत्र प्रत्ययः साधनीयः। अस्तु, पचति तमाम् इत्यत्र तु पचति इति तिङन्तात् तमपप्रत्ययः तिङश्च इति सूत्रं यदस्माभिः पठितं तेन सूत्रेण बोध्यः। एवं खलु। तर्हि तत्र अग्रे कथयति पचति तमाम्। अग्रे कथयति अतिशयिता पाकक्रिया इत्यर्थः। नाम अतिशयेन या पाकक्रिया भवति सः अर्थः वर्तते अस्य पदस्य। तर्हि अत्र अतिशयेन पचति इति विग्रहः कर्तव्यः। पचति इति क्रियापदात् तिङन्तात् तिङश्च इत्यनेन तमप्रत्ययः वक्तव्यः। पचति तम, ततः किमेत् तिङं व्ययघातामद्रव्यप्रकर्ष इत्यनेन सूत्रेण आमु प्रत्ययः। आमु इत्यस्य आम् इति अवशिष्यते। उकारः तत्र न परिगण्यते। इति संज्ञत्वात् वा अथवा उच्चारणार्थकत्वात् वा तस्य निवृत्तिः भवति। समीचीनम्। अतः पचति तम् आम्, पचति तमाम् इति रूपं सिद्धं भवति। व्याख्याता कथयति तिङन्तेषु क्रियाविशेष्यकबोधस्य एव प्रशंसायां रूपप् इति सूत्रभाष्ये प्रपञ्चितत्वात्।
तिङन्तेषु कथित तिङन्तेषु क्रियाविशेष्यकबोधस्य एव तर्हि बोधस्य किं प्रशंसायां रूपपप्रत्ययः भवति नैव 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 तथा न तिङन्तेषु क्रियाविशेष्यकबोधस्य एव परन्तु बोधस्य किम् एव इति नोक्तवान् समग्रं वाक्यं न अत्र पूरितवान् व्याख्याता इति मम भाति प्रशंसायां रूपमिति सूत्रभाष्ये प्रपञ्चितत्वात् क्रियाविशेषकबोधस्य एव भानात् इति वा वक्तव्यम् अथवा क्रियाविशेष्यकबोधस्य एव प्रतीतेः अथवा प्रतीतिः भवति इति प्रशंसायां रूपप इत्यत्र उक्तम् इति भावः समीचीनम् अस्तु कथयति अग्रे कथयन् अस्ति किञ्चित् तेन स्पष्टता स्यात् वा इति अतोऽत्र क्रियायाः एव प्रकर्षः न तु द्रव्यस्य इति भावः नाम क्रियायाः एव अत्र प्रकर्षः अतिशायिता अत्र अवगन्तव्या न तु द्रव्यस्य इति भाष्ये उक्तस्य विषयस्य स्पष्टता भवति अस्तु तर्हि तिङन्तश्च इत्यस्य इदम् अपि उदाहरणं सिद्धम् अत्र एका एव क्रिया स्वीकृता नाम एकमेव तिङन्तं स्वीकृतम् एतादृशानि अन्यानि अपि तिङन्तानि पुरस्कृत्य अस्माभिः तत्र आमुप्रत्ययान्ताः शब्दाः अथवा तमप्रत्ययान्ताः शब्दाः साधयितुं शक्यन्ते विजयते तरां कुरुते तमां पठति तमां लिखति तमाम् अर्थस्तु तत्र अस्माभिः ज्ञायमानः एव वर्तते समीचीनम् अग्रे तत्र अव्ययात् इदानीं तमपः तदन्ताच्च आमोः उदाहरणं कथयति किम् उच्चैस्तमाम् व्याख्याता कथयति आशंसति इति अध्याहार्यम् उच्चैस्तमाम् इति यदि वर्तते क्रिया तर्हि तत्र आशंसति इत्यस्य क्रियायाः प्रयोगः कर्तव्यः इति भावः एवं खलु अतः अग्रे कथयति अतिशयेन उच्चैः आशंसनादिक्रिया इत्यर्थः उच्चैस्तराम् इत्यस्य को अर्थः उच्चैस्तमाम् इत्यस्य को अर्थः अतिशयेन उच्चैः आशंसनादिक्रिया आशंसनं नाम तदेव कथनं प्रशंसनं कथयति अत्र तर्हि कथम् अत्र विग्रहः कथम् अतिशयेन उच्चैः इत्येव विग्रहः अतिशयेन तमविष्टनु इत्यनेन तमप्रत्ययः भवति उच्चैस्तम तस्मात् तमबन्तात् आमुप्रत्ययः तस्य आम् अवशिष्यते उच्चैस्तम आम् मकारोत्तरवर्तिनः अकारस्य लोपः भवति उच्चैस्तमाम् इति अव्ययं तत्र सिद्धं भवति एवं किल अग्रे कथयति अत्रापि क्रियायाः एव प्रकर्षः न तु द्रव्यस्य प्रकृतेपि उच्चैः या क्रिया जायमाना भवति तस्याः प्रकर्षः वर्तते द्रव्यस्य प्रकर्षस्तु नास्ति इति स्पष्टतार्थम् अर्थस्य सुगमतया ज्ञानार्थमिति बोधार्थमिति तत्र व्याख्यात्रा उच्यमानं वर्तते इति भावः समीचीनम् ततः अग्रे कथयति उच्चैस्तमस्तरुः मूले पश्यन्तु द्रव्यप्रकर्षे तु उच्चैस्तमस्तरुः नाम अद्रव्यप्रकर्षे एव उक्तं वर्तते यतः आमुप्रत्ययः अद्रव्यप्रकर्षे एव अतः सर्वत्र स्मारयन् अस्ति न तु द्रव्यस्य प्रकर्षः अत्र तु क्रियायाः एव प्रकर्षः इति सर्वत्र अनुपदमेव स्मारितवान् यतः अद्रव्यप्रकर्षे एव तत्र आमुप्रत्ययः भवति क्रियायाः यदि प्रकर्षः वर्तते अथवा गुणस्य संज्ञायाः वा प्रकर्षः तत्र वर्तते तदा तु आमुः न इति भावः एवं खलु अतः द्रव्यस्य प्रकर्षे तु उच्चैस्तमः तरुः तावदेव
तरुः तत्र द्रव्यभूतः, सः उच्चैस्तमः भवति। तत्र उच्चैः इत्यनेन द्रव्यस्य प्रकर्षः गम्यमानः वर्तते, उच्चैः इति अव्ययेन न तु क्रियायाः प्रकर्षः गम्यमानः वर्तते। अतः तत्र आमुप्रत्ययोऽपि न भवति तमबन्धात्। अतः उच्चैस्तमः तरुः एषः इत्येव व्यवह्रियते। तद् व्याख्याता अस्य विवरणमग्रे कथयन्नस्ति, तदपि पठामः। किं कथयति इति। कथयति अतिशयेन उच्चैः तरुः इत्यर्थः। नाम अयं तरुः अतिशयेन उच्चैः वर्तते। एवं खलु। अग्रे कथयति अत्र उच्चैः तु अप्रकर्षस्य तरौ द्रव्ये, किं कथयति, उच्चैस्तु अप्रकर्षस्य तरौ द्रव्यभानात् आम्नेत्यर्थः। उच्चैः तु अप्रकर्षस्य तरौ, नाम तरौ अप्रकर्षस्य नैव, तरौ द्रव्ये अप्रकर्षस्य भानात् आम्न इति। उच्चैः तु अप्रकर्षस्य इति वक्तव्यं वा अथवा प्रकर्षस्य इति वक्तव्यं वा? यतः तत्र सन्धिविच्छेदं यदा कुर्मः उच्चैस्त्वप्रकर्षस्य न, सम्यक् एव वदामि। उच्चैः इत्यस्य भावः उच्चैस्त्वम्। अहं भ्रान्तः, मया चिन्तितम् उच्चैः तु अप्रकर्षस्य इति न भवति। अतः उच्चैस्त्व एतदनन्तरं तत्र प्रकर्षस्य इत्यनेन सह समासः अवगन्तव्यः। उच्चैस्त्वस्य प्रकर्षः उच्चैस्त्वप्रकर्षः, एवम् अत्र पङ्क्तिः बोध्या। अस्तु, पुनः कथयामि। अत्र उच्चैस्त्वस्य प्रकर्षस्य अर्थात् उच्चैस्त्वप्रकर्षस्य तरौ द्रव्यभानात्, नाम द्रव्यं यः वर्तते तरुः तत्र भानात् आम्न भवति इति भावः। अयं विषयः उक्तः एव व्याख्यात्रा स्वभाषया उच्यमानं वर्तते। अतः अस्माभिः तस्य भाषया अपि अवगन्तव्यं, नाम तस्य शैल्या अपि अवगन्तव्यम्। अस्तु, अग्रे कथयति किन्तमाम् इत्यादौ यस्येति च इति लोपं परत्वात् बाधित्वा ह्रस्वान्तलक्षणनुटः निवृत्त्यर्थम् आमु इति उकारोच्चारणम्। अधुना अत्र उच्यते उकारः उच्चारणार्थकः एव, सत्यम्, इतसंज्ञकः नास्ति, यतः इतसंज्ञायां प्रयोजनं नास्ति। तर्हि तत्र जिज्ञासा जायते, भोः क्वापि आमु, नाम आमु सर्वत्र विहितः, परन्तु क्वापि उकारः तु न श्रुतः, तर्हि अस्य उकारस्य प्रयोजनं किम् इति चेत् तदेव कथयति किन्तमाम् इत्यादौ। किन्तम आम् इत्यवस्थायाम् आदौ आदिशब्देन सर्वेपि आमन्ताः ग्राह्याः तत्र, येषां नाम सर्वेपि तमबन्ताः ग्राह्याः तत्र। कथयति इत्यादौ यस्य च इति लोपं परत्वात् बाधित्वा, नाम लोपस्य बाधं कृत्वा ह्रस्वान्तलक्षणः नुट्। ह्रस्वान्तलक्षणः नुट् कः? ह्रस्वनद्यापो नुट् इति ह्रस्वान्तलक्षणः नुट् भवति। सम्यक्। ह्रस्वान्तलक्षणनुटोः निवृत्त्यर्थं, नाम तस्य निवृत्तिः भवतु आमु इति उकारोच्चारणं। तर्हि तेन स्पष्टीभवति यत् आमि परतः एव नुट् भविष्यति, नाम ह्रस्वान्तात् परतः आमः एव नुट् भविष्यति, आमोः तु नुट् न भविष्यति। यद्यपि अत्र आम् इत्येव अवशिष्यते, परन्तु कुतः तत्रुच्यते? तस्मिन् सति निरनुबन्धकग्रहणे न सानुबन्धकस्य इति परिभाषया नुड्विधौ अस्य न ग्रहणम् इति आमिसर्वनाम्नः इति सूत्रे प्रपञ्चितम् इति। अत्र उकारः वस्तुतः इतसंज्ञकः एव अस्ति, सः अनुबन्धः एव अस्ति, तस्य प्रयोजनमिदमेव, नाम नुट् न भवेत् अत्र। कुतः? यतः अनया परिभाषया तत्र उपस्थातव्यं। का परिभाषा? निरनुबन्धकग्रहणे न सानुबन्धकस्य इति। कोऽर्थः?
नाम निरनुबन्धकस्य ग्रहणं यदि क्वापि कृतं तर्हि सानुबन्धकस्य ग्रहणं न भविष्यति। यथा उदाहरणाय ह्रस्व नद्यापो नुट् इत्यत्र कस्य नुड् विधीयते? आमः नुड् विधीयते। आम् कीदृशः? निरनुबन्धको वा सानुबन्धको वा इति चेत् निरनुबन्धकः वर्तते। अर्थात् स्पष्टः विषयः भवति। निरनुबन्धकः आम् यदा परतः वर्तते तादृशस्य एव निरनुबन्धकस्य आमः नुडागमः भविष्यति। सानुबन्धकः आम् कः वर्तते? अत्र पठितः आमु, तत्र उकारस्य इति संज्ञा भवति, सः अनुबन्धः वर्तते तत्र। एवं खलु? तस्मिन् सानुबन्धके परतः तु नुट् न विहितः खलु। अतः निरनुबन्धकग्रहणेन सानुबन्धकस्य नाम नुड्विधौ निरनुबन्धकस्य एव ग्रहणं कृतं वर्तते। अतः सानुबन्धकस्य आमोः ग्रहणं कर्तुं न शक्यते इति परिभाषा एव वर्तते। एषा च परिभाषा अत्रैव नियमनं करोति इति नास्ति, अन्यत्रापि बहुत्र नियमनं करोति। समीचीनं कथयति इति परिभाषया नुड्विधौ अस्य न ग्रहणं, नाम नुड्विधौ अस्य ग्रहणं न भवति इति। ग्रहणम् इत्यादि नाम इदं विवेचनं तत्र आमिसर्वनाम्नः इति सूत्रभाष्ये प्रपञ्चितं, तत्र अयं विषयः उक्तः वर्तते, ततः वयं वदन्तः स्मः इति भावः। समीचीनम् इति एतावान् विशेषः तत्र किमेत्निङं व्ययघादाम्बद्रव्यप्रकर्षे इति सूत्रे भवति। समीचीनं। ततः इदानीं वयम् अग्रिमं सूत्रम् अत्र पठामः। अग्रिमं सूत्रं च भवति एवं: द्विवचनविभज्योपपदेतरवीयसुनौ इति। सम्यक्। द्विवचनविभज्योपपदे प्रकृतसूत्रे द्विवचनविभज्योपपदे इति एकं सूत्रम् इति एकं पदं भवति, सप्तम्यन्तं पदं भवति, सप्तमीविभक्तेः एकवचनान्तं भवति। तरवीयसुनौ इति प्रथमान्तं भवति, प्रथमाविभक्तेः द्विवचनान्तं भवति। आहत्य द्वे पदे अस्मिन् सूत्रे वर्तेते। विग्रहः द्रष्टव्यः। व्याख्याता विग्रहं प्रति अस्मान् नयन्नस्ति। कथयति आदौ द्विवचन नाम द्विवचनविभज्योपपदे इत्यत्र पूर्वपदं यद् वर्तते द्विवचन इति, तत्र वचन इत्यस्य कः अर्थः इति कथयन्नस्ति। कथयति उच्यते अनेन इति वचनं, नाम येन उच्यते तद् वचनम् इति कथ्यते। समीचीनम्। अग्रे कथयति द्वयोः अर्थयोर्वचनं द्विवचनम्। आदौ वचनशब्दस्य प्रकृतिप्रत्ययः कः, नाम सत्यं वचनशब्दस्य प्रकृतिप्रत्ययः कः इति इति तस्य विग्रहम् उक्तवान्। वच धातुः ल्युटि सति वचनमिति सिद्धं भवति। तदनन्तरं द्विवचनशब्दस्य विग्रहं कथयति द्वयोः अर्थयोः वचनं द्विवचनं। द्व्यर्थप्रतिपादकम् इति यावत्, नाम द्वयोः अर्थयोः प्रतिपादकं यद्वचनं भवति तद्वचनं द्विवचनं भवति। समीचीनम्। अथवा साक्षात् द्वयोः वचनं द्विवचनम् इत्यपि वक्तुं शक्नुमः। एवं खलु। अग्रे कथयति न द्विवचनं क्षन्तव्य अग्रे कथयति न द्विवचनसंज्ञकम् इह गृह्यते व्याख्यानात्। नाम यथा औ औट् भ्यां भ्यां भ्याम् ओस् इत्यादीनां द्विवचनसंज्ञा भवति, तद्वत् तस् थस् वस् आताम् आथां महिं वहि एतेषां प्रत्ययानां द्विवचनसंज्ञा भवति खलु। तद्विवचनं तु अत्र द्विवचनशब्देन न गृह्यते। कुतः? व्याख्यानात्। यतः तयोः अर्थः अत्र नापेक्षितः, अथवा तयोः ग्रहणम् अत्र नापेक्षितम् इति भावः।
अग्रे कथयति विभक्तव्यं विभज्यं नाम इदानीं द्विवचन इत्यस्य विषये उक्तवान्, विभज्य इत्यस्य विषये कथयन् अस्ति। यथा द्विवचनविभज्योपपदे इति समग्रस्य पदस्य विग्रहः खलु ज्ञेयः, तदर्थं सर्वं यद्यद् अपेक्षितं तत्सर्वं कथयन् अस्ति। विभक्तव्यम् अर्थात् विभज्यं। विभक्तव्यम् इत्यस्यापि अर्थः यदि इतोपि सरलतया वक्तव्यः तर्हि विभक्तुं योग्यं यद् भवति तद् विभज्यं भवति। कथयति ऋहलोः इति ण्यतं, कथयति ऋहलोर्ण्यतं ऋहलोर्ण्यत् इति ण्यतं बाधित्वा निपातनाद्यत् नाम निपातनात् नाम अत्र यद्यपि कृत्यप्रत्ययः ण्यत् प्राप्तः आसीत् ऋहलोर्ण्यत् तदग्रे पठिष्यत्, तथापि निपातनात् अत्र यत् प्रत्ययः भवति इति भावः। समीचीनम्। अग्रे कथयति द्विवचनञ्च विभज्यञ्च इति समाहारद्वन्द्वः। एवं किल द्विवचनविभज्यं नाम इदानीं समग्रस्य पदस्य विग्रहं कथयन् अस्ति। द्विवचनञ्च विभज्यञ्च द्विवचनविभज्यम् इति एतावता उक्तवान्, नाम द्विवचनविभज्य एतावत् पर्यन्तम् उक्तवान् अस्ति। उपपदे इत्यपि तत्र वर्तते। अग्रे कथयति द्विवचनविभज्यं च तद् उपपदञ्च इति कर्मधारयः। तदनन्तरं नाम एतावत् विगृह्य आदौ समाहारद्वन्द्वः कृतः, ततः परं कर्मधारयः अत्र उच्यते। द्विवचनविभज्यञ्च तदु उपपदञ्च द्विवचनविभज्योपपदम् एवं कर्मधारयः भवति। तस्मिन् द्विवचनविभज्योपपदे एवं रीत्या अत्र समासः यः वर्तते तस्य विग्रहः सूक्ष्मतया अस्माभिः ज्ञातव्यः भवति। अग्रे कथयति व्याख्यातारं पश्यामः। द्व्यर्थप्रातिपदिके विभक्तव्यविषयके च उपपदे नाम द्विविधम् उपपदम् अत्र अपेक्षितम्। एकं तु द्व्यर्थप्रातिपदिकं, विभक्तव्यविषयके च उपपदे नाम विभक्तव्यविषयकञ्च उपपदम् अपेक्षितं। द्व्यर्थप्रातिपदिकम् उपपदं विभक्तव्यविषयकञ्च उपपदं, तेषाम् इतोपि स्पष्टता उदाहरणेषु भविष्यति। उपपदे किमुक्तं विभक्तव्यविषयके च उपपदे सति इति फलितं, नाम अयम् अर्थः अत्र लब्धो भवति। समीचीनम्। अग्रे कथयति प्रातिपदिकात् इति तिङः इति चानुवर्तते। समीचीनं। प्रकृतिप्रातिपदिकात् इत्यस्य अनुवर्तनं भवति, किञ्च तिङः इत्यस्यापि अनुवर्तनं भवति इति भावः। समीचीनं। वस्तुतः तद्धिताः प्रत्ययः परश्च एतदपि अनुवर्तते। कथयति अग्रे सुबन्तात् तद्धितोत्पत्तिः इति सिद्धान्तात् अयं सिद्धान्तः अस्माभिः आरम्भे एव पठितः तद्धितेषु। सुबन्तत्वं प्रातिपदिकविशेषणं लभ्यते, नाम सुबन्तत्वम् अत्र प्रातिपदिकस्य विशेषणं लभ्यते। एवं खलु, अतः तत्र सूत्रार्थे तस्य प्रयोजनं भविष्यति। कथयति फलितमाह द्वयोः एकस्य इत्यादिना इति। मूले पश्यन्तु सूत्रार्थं द्वयोः एकस्य अतिशये विभक्तव्ये च उपपदे। एवं खलु, द्विविधः अर्थः अस्ति अत्र। द्वयोः अपि अर्थयोः पृथक् पृथक्तया अग्रे उदाहरणानि अपि दास्यन्ते वा न वा। द्वयोः एकस्य अतिशये विभक्तव्ये च उपपदे, एवं खलु इति अर्थद्वयं वर्तते। सुक् तिङन्तात् एतौ स्तः, नाम सुबन्तात् तिङन्तात् च एतौ प्रत्ययौ भवतः कौ तरप् अपि च ईयसुनौ ईयसुन् इत्येतौ द्वौ प्रत्ययौ भवतः। तरबपि भवति ईयसुन्नपि भवति इति भावः।
समीचीनम्। अग्रे कथयति आम् व्याख्याता सूत्रार्थसम्बन्धिनीः काश्चन इतोपि स्पष्टताः कुर्वन् वर्तते व्याख्याता। कथयति द्वयोः मध्ये अन्यतरापेक्षया अतिशयविशिष्टस्वार्थवृत्तेः विभागप्रयोजकीभूतधर्मवाचकात् च शब्दात् स्वार्थेतरबीयसुनौ स्तः इति यावत् सरलीकृत्य सूत्रार्थमितोपि कथयन्नस्ति। नाम द्वौ कौचनस्तः, पुनः पश्यन्तु आरम्भात् एतं सूत्रार्थं, द्वौ कौचनस्तः तयोः मध्ये अन्यतरापेक्षया नाम कस्यचित् अन्यतरस्य अपेक्षया अतिशयविशिष्टस्वार्थवृत्तेः नाम अतिशयसहितस्वार्थवृत्तेः अतिशयस्वार्थवृत्तिः यः शब्दः तस्मात् इति एकः अर्थः। द्वितीयः कः? विभागप्रयोजकीभूतधर्मवाचकात् च शब्दात्। विभागप्रयोजकीभूतः विभागप्रयोजकीभूतस्य धर्मस्य वाचकः यः शब्दः तद् उदाहरणे स्पष्टीभविष्यति। तादृशशब्दात् स्वार्थे तरबीयसुनौ स्तः। तर्प इति अपि च ईयसुन् इति एतौ द्वौ प्रत्ययौ भवतः इति यावत् नाम अयं सूत्रस्य अर्थो भवति। समीचीनम्। ततः कथयति अग्रे यद्यपि इति कथयति यद्यप्यत्र द्वे सुबन्ततिङन्ते प्रकृति, एका प्रकृतिः का सुबन्तप्रकृतिः, अपरा प्रकृतिः का तिङन्तप्रकृतिः। यथा सुबन्तादपि एतौ प्रत्ययौ भवतः, तिङन्तादपि एतौ प्रत्ययौ भवतः। कथयति द्वौ च प्रत्ययौ अपि अत्र द्वौ स्तः एवं किल। तथापि न यथासङ्ख्यं नाम तथापि यथासङ्ख्यमनुदेशः समानम् इति अत्र नोपतिष्ठते। कुतः? कथयति व्याख्यानादिदम् इति। अग्रे कथयति अथ द्विवचनोपपदे उदाहरति। इदानीं सूत्रार्थः उक्तः, इदानीं क्रमशः उदाहरणानि उपस्थापयन्नस्ति। उदाहरणानाम् अर्थापगमनं विधाय सूत्रार्थे यद्यपि सूत्रार्थात् उदाहरणस्य अर्थः अवगम्यते, परन्तु कदाचित् उदाहरणं दृष्ट्वापि सूत्रार्थः अनुमेयः भवति। नाम सूत्रार्थस्य पूर्णतया स्पष्टतार्थं यत्नः कर्तव्यः भवति। यतः उदाहरणानि श्रुतपूर्वाणि कदाचित् प्रसिद्धानि भवन्ति, तेषाम् अर्थमपि जानीयामः, परन्तु केन सूत्रेण तस्य सूत्रार्थस्य अत्र कथं सङ्गतिः इत्यादिकं कदाचित् उदाहरणं दृष्ट्वापि स्पष्टतां याति इति मम भावः। यद्यपि इदं तु सत्यमेव यत् सूत्रार्थं दृष्ट्वा उदाहरणस्य सङ्गतिः अथवा सूत्रार्थम् अवगत्य उदाहरणस्य वस्तुतः अर्थः अवगतः भवति इति भावः। परन्तु नाम अत्र पारम्परिकपद्धतौ तु वयं सूत्रमादौ उपस्थापयामः, तस्य अर्थमादौ कथयामः, तदनन्तरम् उदाहरणं उपस्थापयामः, तदनन्तरं तस्य प्रत्युदाहरणं, तत्र सिद्धान्तः च कोऽपि अस्ति, एवं रीत्या क्रमेण गच्छामः। आधुनिकपद्धतौ नाम व्याकरणस्यापि आधुनिकपद्धतौ तत्र भिन्नाः प्रकाराः अपि दृश्यन्ते। आधुनिकव्याकरणशिक्षणपद्धतौ तत्र सर्वादौ तद् उदाहरणसम्बन्धीनि सरलानि वाक्यानि उच्यन्ते। तेषु सरलेषु वाक्येषु तानि उदाहरणानि भवन्ति। पश्चात् नियमः उच्यते। पश्चात् तत्र पूर्वपक्षः समाधानम् अथवा प्रत्युदाहरणादिकमिति एवं रीत्या उच्यते। परन्तु शुद्धायां शास्त्रीयायां परम्परायां तु येन क्रमेण वयं पठन्तः स्मः तथैव आदौ सूत्रं, सूत्रार्थः, उदाहरणम् इत्यादिकम्। अस्तु भवतु। अत्र किञ्चित् अतिरिक्तम् उक्तम्। इतः परं नाम अथ द्विवचने उदाहरति इत्यतः परम् अस्माभिः अग्रिमे पाठे पठिष्यते। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः।
मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु प्रागीवीयप्रकरणस्यास्य अस्माकं क्रमे तत्र पञ्चमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।